ॐ अस्य श्रीमेधादक्षिणामूर्तिमहामन्त्रस्य सुखब्रह्मा गायत्री छन्दः मेधा दक्षिणामूर्तिर्देवता मेधाबीजम् प्रज्ञाशक्तिस्वाहा कीलकं मेधा दक्षिणामूर्तिप्रसादसिद्ध्यर्थे जपे विनियोगः। ज्ञानं भस्मं व्यापाण्डुराङ्गशशिशकलधरो ज्ञानमुद्राक्षमाला वीणापुस्तेर्विराजत्करकमलधरो लोकपट्टाभिरामः। व्याख्यापीठे निषण्णा मुनिवरनिकरैः सेव्यमानप्रसन्नः। सव्यालकृत्तिवासा सततवतु नो दक्षिणामूर्तिमीशः। मूलमन्त्रः। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा। ॐ अस्य श्रीमेधादक्षिणामूर्तिमहामन्त्रस्य सुखब्रह्मा गायत्री छन्दः मेधा दक्षिणामूर्तिर्देवता मेधाबीजम् प्रज्ञाशक्तिस्वाहा कीलकं मेधा दक्षिणामूर्तिप्रसादसिद्ध्यर्थे जपे विनियोगः। ज्ञानं भस्मं व्यापाण्डुराङ्गशशिशकलधरो ज्ञानमुद्राक्षमाला वीणापुस्तेर्विराजत्करकमलधरो लोकपट्टाभिरामः। व्याख्यापीठे निषण्णा मुनिवरनिकरैः सेव्यमानप्रसन्नः। सव्यालकृत्तिवासा सततवतु नो दक्षिणामूर्तिमीशः। मूलमन्त्रः। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा। ॐ अस्य श्रीमेधादक्षिणामूर्तिमहामन्त्रस्य सुखब्रह्मा गायत्री छन्दः मेधा दक्षिणामूर्तिर्देवता मेधाबीजम् प्रज्ञाशक्तिस्वाहा कीलकं मेधा दक्षिणामूर्तिप्रसादसिद्ध्यर्थे जपे विनियोगः। ज्ञानं भस्मं व्यापाण्डुराङ्गशशिशकलधरो ज्ञानमुद्राक्षमाला वीणापुस्तेर्विराजत्करकमलधरो लोकपट्टाभिरामः। व्याख्यापीठे निषण्णा मुनिवरनिकरैः सेव्यमानप्रसन्नः। सव्यालकृत्तिवासा सततवतु नो दक्षिणामूर्तिमीशः। मूलमन्त्रः। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा। ॐ अस्य श्रीमेधादक्षिणामूर्तिमहामन्त्रस्य सुखब्रह्मा गायत्री छन्दः मेधा दक्षिणामूर्तिर्देवता मेधाबीजम् प्रज्ञाशक्तिस्वाहा कीलकं मेधा दक्षिणामूर्तिप्रसादसिद्ध्यर्थे जपे विनियोगः। ज्ञानं भस्मं व्यापाण्डुराङ्गशशिशकलधरो ज्ञानमुद्राक्षमाला वीणापुस्तेर्विराजत्करकमलधरो। पीठे निषण्णा मुनिवरनिकरैः सेव्यमान प्रसन्नः। सव्यालकृत्तिवासा सततवतु नो दक्षिणामूर्तिमीशः। मूलमन्त्रः। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा। ॐ अस्य श्रीमेधादक्षिणामूर्तिमहामन्त्रस्य सुखब्रह्म। गायत्री छन्दः मेधा दक्षिणामूर्तिर्देवता मेधाबीजम्। प्रज्ञाशक्ति स्वाहा कीलकं मेधा दक्षिणामूर्तिप्रसादसिद्ध्यर्थे जपे विनियोगः। ज्ञानं भस्मं व्यापाण्डुराङ्गशशिशकलधरो ज्ञानमुद्राक्षमाला वीणापुस्तेर्विराजत्करकमलधरो लोकपट्टाभिरामः। व्याख्यापीठे निषण्णा मुनिवरनिकरैः सेव्यमान प्रसन्नः। सव्यालकृत्तिवासा सततवतु नो दक्षिणामूर्तिमीशः। मूलमन्त्रः। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा। ॐ अस्य श्रीमेधादक्षिणामूर्तिमहामन्त्रस्य सुखब्रह्म। गायत्री छन्दः मेधा दक्षिणामूर्तिर्देवता मेधाबीजम्। प्रज्ञाशक्ति स्वाहा कीलकं मेधा दक्षिणामूर्तिप्रसादसिद्ध्यर्थे जपे विनियोगः। ज्ञानं भस्मं व्यापाण्डुराङ्गशशिशकलधरो ज्ञानमुद्राक्षमाला वीणापुस्तेर्विराजत्करकमलधरो लोकपट्टाभिरामः। व्याख्यापीठे निषण्णा मुनिवरनिकरैः सेव्यमान प्रसन्नः। सव्यालकृत्तिवासा सततवतु नो दक्षिणामूर्तिमीशः। मूलमन्त्रः। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा। ॐ अस्य श्रीमेधादक्षिणामूर्तिमहामन्त्रस्य सुखब्रह्म। गायत्री छन्दः मेधा दक्षिणामूर्तिर्देवता मेधाबीजम्। प्रज्ञाशक्ति स्वाहा कीलकं मेधा दक्षिणामूर्तिप्रसादसिद्ध्यर्थे जपे विनियोगः। ज्ञानं भस्मं व्यापाण्डुराङ्गशशिशकलधरो ज्ञानमुद्राक्षमाला वीणापुस्तेर्विराजत्करकमलधरो लोकपट्टाभिरामः। व्याख्यापीठे निषण्णा मुनिवरनिकरैः सेव्यमान प्रसन्नः। सव्यालकृत्तिवासा सततवतु नो दक्षिणामूर्तिमीशः। मूलमन्त्रः। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा। ॐ अस्य श्रीमेधादक्षिणामूर्तिमहामन्त्रस्य सुखब्रह्म। गायत्री छन्दः। छन्दः मेधा दक्षिणामूर्तिर्देवता मेधाबीजम्। प्रज्ञाशक्ति स्वाहा कीलकं मेधा दक्षिणामूर्तिप्रसादसिद्ध्यर्थे जपे विनियोगः। ज्ञानं भस्मं व्यापाण्डुराङ्गशशिशकलधरो ज्ञानमुद्राक्षमाला वीणापुस्तेर्विराजत्करकमलधरो लोकपट्टाभिरामः। व्याख्यापीठे निषण्णा मुनिवरनिकरैः सेव्यमानप्रसन्नः। सव्यालकृत्तिवासा सततवतु नो दक्षिणामूर्तिमीशः। मूलमन्त्रः। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा। ॐ अस्य श्रीमेधादक्षिणामूर्तिमहामन्त्रस्य सुखब्रह्मा। गायत्री छन्दः मेधा दक्षिणामूर्तिर्देवता मेधाबीजम्। प्रज्ञाशक्ति स्वाहा कीलकं मेधा दक्षिणामूर्तिप्रसादसिद्ध्यर्थे जपे विनियोगः। ज्ञानं भस्मं व्यापाण्डुराङ्गशशिशकलधरो ज्ञानमुद्राक्षमाला वीणापुस्तेर्विराजत्करकमलधरो लोकपट्टाभिरामः। व्याख्यापीठे निषण्णा मुनिवरनिकरैः सेव्यमानप्रसन्नः। सव्यालकृत्तिवासा सततवतु नो दक्षिणामूर्तिमीशः। मूलमन्त्रः। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा। ॐ अस्य श्रीमेधादक्षिणामूर्तिमहामन्त्रस्य सुखब्रह्मा। गायत्री छन्दः मेधा दक्षिणामूर्तिर्देवता मेधाबीजम्। प्रज्ञाशक्ति स्वाहा कीलकं मेधा दक्षिणामूर्तिप्रसादसिद्ध्यर्थे जपे विनियोगः। ज्ञानं भस्मं व्यापाण्डुराङ्गशशिशकलधरो ज्ञानमुद्राक्षमाला वीणापुस्तेर्विराजत्करकमलधरो लोकपट्टाभिरामः। व्याख्यापीठे निषण्णा मुनिवरनिकरैः सेव्यमानप्रसन्नः। सव्यालकृत्तिवासा सततवतु नो दक्षिणामूर्तिमीशः। मूलमन्त्रः। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा। ॐ अस्य श्रीमेधादक्षिणामूर्तिमहामन्त्रस्य सुखब्रह्मा। गायत्री छन्दः मेधा दक्षिणामूर्तिर्देवता मेधाबीजम्। प्रज्ञाशक्ति स्वाहा कीलकं मेधा दक्षिणामूर्तिप्रसादसिद्ध्यर्थे जपे विनियोगः। ज्ञानं भस्मं व्यापाण्डुराङ्गशशिशकलधरो ज्ञानमुद्राक्षमाला वीणापुस्तेर्विराजत्करकमलधरो लोकपट्टाभिरामः। व्याख्यापीठे। पीठे निषण्णा मुनिवरनिकरैः सेव्यमान प्रसन्नः। सव्यालकृत्तिवासा सततवतु नो दक्षिणामूर्तिमीशः। मूलमन्त्रः। ॐ नमो भगवते दक्षिणामूर्तये।